अष्टादशश्लोकी गीता वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ॐ श्री परमात्मने नमः। अष्टादशश्लोकी गीता अर्जुन उवाच निमितानि च पश्यामि विपरीतानि केशव न च अनुपश्यामि हत्वा स्वजनमाहवे। श्रीभगवानुवाच योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समो भूत्वा समत्वं योग उच्यते। कर्मेन्द्रियाणि संयम्य यस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। श्रद्धावान् लभते ज्ञानं तत्परा संयतेन्द्रिय ज्ञानं लब्ध्वा परां शान्तिम् अधीरेणाधिगच्छति। यतेन्द्रियमनोर्बुद्धिः मुनिर्मुख्यपरायणः विगतच्छावय क्रोधो नासदा मुक्त एव सः। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगः भवति दुःखः। दैवी ह्येषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तिरन्ति ते। अग्निर्ज्योतिरः शुक्लः षण्मासोत्तरायणं तत्कृपया गच्छन्ते ब्रह्म ब्रह्मोऽविदो जनाः। अपि ते सुधुराचार्यो भजते मामनन्यभाक् साधुरेव समर्थव्यः सम्यग्वेदोऽभिधैषः। यो मार्गगमनार्थं च व्यक्तिलोकमहेश्वरम् असङ्गूढसमत्वेषु सर्वपापैः प्रमुच्यते। मत्कर्मकर्मात् परमो मद्भक्तः सङ्गवर्जितः निर्भयः सर्वभूतेषु यः समानीति पाण्डव। श्रेयो हि ज्ञानमभ्यासात् चारं ध्यानं विशिष्यते। ध्यानात् कर्म फलत्यागस्गाच्छन्ति नरन्तरं। क्षेत्रं चापि मां विद्धि सर्वक्षेत्राय स भारत। क्षेत्रं ज्ञानं मतं ज्ञानं मतं मम मामेचो व्यभिचारेण भक्तियोगेन सेवते। सगुणान् सामतीत्यैतान् ब्रह्मभूयाय कल्पते। निर्माणमोहाजितसङ्गदोषा अधमात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंग्रहैः कथ्यन्ते मूढा बदनं क्रियन्ते। योगशास्त्रविमुक्तेः वर्ते कामकारतः न स सिद्धिमवाप्नोति न सुखं न पराङ्गतिम्। मनः प्रसाद सौम्यत्वं मौनमात्मनिग्रहः भावशुद्धिरेतत्त्वं तपो मामसमुच्यते। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। गीतामाहात्म्यं गीतासारमिदं पुण्यं यः पठेत् सुसमाहितः विष्णुलोकमवाप्नोति भयशोकविनाशनम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अष्टादशश्लोकी गीता।